तथा तासाम् वदन्तीनाम् परुषम् दारुणम् बहु राक्षसीनामसौम्यानाम् दुर्योधनकात्मजा एवमुक्ता तु वैदेही राक्षसीभिर्मनस्विनी उवाच परमत्रस्ता बाष्पगर्गदया गिरा न मानुषी राक्षसस्य भार्या भवितुमर्हति कामम् खारुतमाम् सर्वाः न करिष्यामि वो वचः सा राक्षसी मध्यगता सीता सुरसुतोपमा न शर्मलेभे दुःखार्ता रावणेन चितर्जिता वेपते स्मादिकम् सीता दिशन्तीवाङ्गमात्मनः वने युधपरिभ्रष्टा मृगी कोकैर्वार्दिता सा क्वशोकस्य विपुलाम् शाखामालम्ब्य पुष्पिताम् इन्द्रयामास शोकेन भक्तारम् भग्नमानसा सा स्नापयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति सा वेपमाना पतिता प्रवाते कदलीयधा राक्षसीनाम् भयत्रस्ता विवर्णवदना भवतु तस्याः सा दीर्घविपुला वेपन्त्या सीतया तदा दृशे कम्पिनी देवी ज्याळीव परिसर्पति सा निःश्वसन्ती दुःखार्ता शोकोपहतचेतना आर्ताव्यसृजदस्रोणि मैथिली विरलापः हा रामीति च दुःखार्ता हा पुनर्लक्ष्मणेति च हा श्वश्रु मम कौसल्ये हा सुमित्रे सुधाम्नि लोकप्रवादः सत्योऽयम् पण्डितैः समुदाहृतः अकाले दुर्लभो मृत्युः स्त्रिया वा पुरुषस्य वा यत्राहमेवम् क्रूराभिराक्षसीभिरार्दिता जीवाम् हीना रामेण मुहूर्तमपि दुःखिता एषाल्पपुण्या कृपणा विनशिष्याम्यना भवतु समुद्रमध्ये नौः पूर्णा वायुवेगैर्वाहता भर्तारम् तमपश्यन्ती राक्षसी वशमागता सीताम् खलु शोकेन कूलम् त्वयहतम् यथा तम् पद्मदलपत्राक्षम् सिंहविक्रान्तगामिनम् धन्याः पश्यन्ति मे नाथम् कृतज्ञम् प्रियवादिनम् सर्वथा तेन दीनायाः रामेण विदितात्मना तीक्ष्णम् विषमिवास्वाद्य दुर्लभम् मम जीवितम् ईदृशम् तु मया पापम् पुरा जन्मान्तरे कृतम् येनेदम् प्राप्यते दुःखम् मया घोरम् सुदारुणम् जीवितम् त्यक्तुमिच्छामि शोकेन महतावृता राक्षसीभिश्च रक्ष्यम् च रामो न साध्यते मया दिगस्तु खलु मानुष्यम् दिगस्तु परवस्यताम् न शक्यम् यत्परित्यक्तुमात्मच्छन्देन जीवितम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 25 सर्गः आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् जयत्यतिबलो रामो लक्ष्मणस्य महाबलः राजः येति सुग्रीवो राघवेणाभिपालितः दासोऽहम् कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनूमान् विकृतैन्यानाम् निहन्ता मारुतात्मजः न रावणसहस्रम् मे युद्धे प्रतिफलम् भवेत् इदाभिस्तु प्रहरतपादपैश्च सहस्रशः अर्धयित्वा पुरीम् लङ्काम् अधिवाद्य च मैथिली समृद्धार्धो गमिष्यामि विशदाम् सर्वरक्षसाम् श्रीरामाय नमः।